ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ ध्यानम् पाराचर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरहः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसि नः श्रेयसे मूकं करोति वाचालम् पङ्गुं लङ्घयते यत्कृपातमहं वन्दे परमानन्दमाधवम् यम् ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः गायन्ति यं सामगाः ध्यानावस्थिततद्गते मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः हरिः ओ